विनायकं रामकृष्णं वराहपदराय च नमो नमो। ॐ गणेशाय देवकीनन्दनाय कौसल्यानन्दनाय श्रीपुरुषोत्तमाय जगन्नाथाय च नमो नमो। ॐ व्यासदेवाय जगन्नाथदासाय नमो नमो। जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ। अद्य मुराः आनन्दप्रदानः सर्वजनान् ओडिया भाषायां विरचितं श्री जगन्नाथ दासस्य विषये किञ्चित् कथयामि। कथनार्थम् अभिप्रायः करोमि। भवतः सर्वे जगन्नाथ विषये जगन्नाथ दासस्य विषये बहुलभावे ज्ञानं सन्ति। अहं मुडाः आनन्दः तथापि किञ्चित् अभिभाषणं करणार्थम् अभिप्रायः करोमि। श्री जगन्नाथदासः एकाधारे एकः सन्तः आसीत्, एकः कविः आसीत्, एकः भक्तः आसीत्। सः आजीवनं ब्रह्मचारी आसीत्। सः बाल्यकालात् बहवः संस्कृतभाषायां विभिन्न पुराणाः अध्ययनम् अकरोत्। संस्कृत भाषायाः सः पारङ्गमः आसीत्। सः भगवान् दास च पद्मावती देवी कुले जन्मलाभः अकृवन्। सन 1487 भाद्रव शुक्ल अष्टमी अर्थात राधाष्टमी बुधवासरे अनुराधा नक्षत्र वृश्चिक चंद्र मध्याह्न महेंद्र मुहूर्ते
जन्मः अभवत् सहम पुनरापि कथयामि सः अर्थात जगन्नाथदासः बाल्यात् धीरः शान्तः नम्रः भद्रः आसीत्। सः स्वल्पवयसि रामायणं महाभारतं च श्रीमद्भागवतं गीता आदि अध्ययनम् अकुर्वन् च सः मेधावी आसीत्। तस्य विपुलपरिमाणे ज्ञानम् अस्ति। सः बाल्यात् आध्यात्मिकक्षेत्रे तस्य मनः समर्पयति। तस्य मनः समर्पणम् आसीत्। अपि तु सः षड्दर्शने पारङ्गमः आसीत्। कारणं सः मेधावी आसीत्। बाल्यात् विभिन्न पुराणपुस्तकादि अध्ययनम् अकरोत्, परिपूर्णम् अकरोत्। यदा सः यौवनावस्थायां पदार्पणम् अकरोत्, सः आजीवन ब्रह्मचारी रूपेण भगवद् विश्वास च भक्ति तस्य जीवनस्य पाथेयः भवति। अतः सः ब्रह्मचारी भवति। सः विभिन्न तर्क वितर्के भाग नीत्वा अनेक विद्वान पराजितः अकुर्वन्। कारणं सः मेधावी आसीत्। एकदा जगन्नाथदासस्य माता पद्मावती पुत्र जगन्नाथं जनानां हिताय च ओडिया भाषायां ओडिया भाषया भागवतं लेखनीकरणार्थम् अनुरोधः करोमि। ये अनुरोधः करोति। मातुः अनुरोधः श्रुत्वा जगन्नाथदासः व्यासदेव रचितं भागवतं ओडिया भाषायाम् अनुवादं करणार्थं प्रतिज्ञाबद्धः। ततः परवर्ती समये भगवान जगन्नाथ महाप्रभुः कृपया
माध्यमेन तस्य करुणा माध्यमेन श्री जगन्नाथदासः भागवतम् अनुवादं परिपूर्णः करोति। एकदा निशाकाले जगन्नाथदासः भगवान् जगन्नाथं प्रार्थयामि, प्रभु मा रक्षा कुरु, अहं मातुः उपदेशं मातुः अनुरोधं रक्षा करोमि। सा परामर्श मम परि अस्ति, अतः अहम् इदं भागवतं ग्रन्थं परिपूर्णः किमर्थं करोमि, अहं मूढः अस्मि, अतः भवतः मम परि कृपा करोतु, मां सहायता करोतु। ततः भगवान् महाप्रभु जगन्नाथ तस्य परि सन्तुष्टः भवित्वा पदं परिपदं कथयति। ततः जगन्नाथदासः लिखति, एषः प्रकारेण ओडिया भागवतं परिपूर्णः अभवत्। कारणम् इदं ग्रन्थं जनानां हिताय च लेखनी अभवत्। पुनश्चापि परवर्ती काले यदा प्रभु श्री चैतन्य गौरांग चैतन्य उत्कलं प्रदेशम् आगमनं शिष्यैः सह अकुर्वन्, तदा सः जगन्नाथदासस्य अतीव प्रेमं दर्शनं कृत्वा ईश्वरोपरि अतीव विश्वास आसीत् भवित्वा सः अति बड़ी उपाधि प्रदानम् अकरोत्। ततः जगन्नाथदासः समग्र उत्कल प्रदेशे अति बड़ी रूपेण विख्यातः अभवत्। यदा जगन्नाथदासः चैतन्य महाप्रभुम् अनुरोधो करोति, भवतः मां दीक्षा प्रदानं करोतु। ततः गौरांग महाप्रभु चैतन्य महाप्रभु वारणं कृत्वा सः बलरामदासं प्रेषयति। फलेन बलरामदासः जगन्नाथदासं दीक्षा प्रदानं करोति च मंत्र ददाति, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। इदं महामन्त्रं बलरामदासः जगन्नाथदासं दीक्षा प्रदानं करोति। परवर्ती समये
समग्र उत्कल प्रदेशे इदं महामन्त्रं लकमुखे आदृतः अभवत् भवति च भविष्यति। पुनः अत्र एकः भवतः प्रश्नः अस्ति। यदा बलरामदासः जगन्नाथदासं दीक्षा प्रदानम् अकरोत् सः हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। किमर्थं प्रथमतः हरे राम परे हरे कृष्ण अवदत्? मम अपि प्रथमतः मम हृदये अपि शंका संचारितः अभवम्। कारणं सर्वोपरि त्रेतया युगे प्रभु श्रीरामचन्द्रः जन्मः अभवत्। परवर्ती काले द्वापर युगे कृष्ण अवतारः अभवत्। अतः प्रथमे रामः परवर्ती कृष्णः समुचितः अस्ति, समुचितः आसीत् च समुचितः भविष्यति। कारणं प्रथम अवतारः रामः, ततः कृष्णः अवतारः आसीत्। अतः बलरामदासः जगन्नाथदासं दीक्षा प्रदानं समये प्रथमे हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे इदं महामन्त्रं प्रदानम् अकरोत्। परिशेषे अहं जगन्नाथदासस्य तिरोधानविषये किञ्चित् कथयामि। सः यदा हरिनाम संकीर्तनम् अकुर्वन् तदा तस्य प्राणवायुः समापनः अभवत्। एषः 1547 ख्रीष्टाब्द आसीत्। एषः माघ शुक्ल सप्तमी वासः आसीत्। सः 1547 ख्रीष्टाब्दे इहलीला स्मरणम् अकरोत्। अतः प्रभु जगन्नाथ कृपायाः भक्त जगन्नाथदासः भागवत ओडिया अनुवादः परिपूर्णः अकरोत्। कारणं
इदं ग्रंथम जनानां हिताय च जनानां मंगलार्थम कृतिः भवति। फलेन लोकाभिमुखे जनमुखे आबालवृद्धवनितायाः आदृतः भवति अभवत् च भविष्यति। अतः जगन्नाथदासः एकाधारे सन्तः आसीत्, कविः आसीत् च भक्तः आसीत्। अतः जय जगन्नाथः, जय जगन्नाथः। धन्यवादः। नमो नमः।